तीर्थराज प्रयाग की जय, त्रिवेणी संगम की जय, त्रिवेणी माधव भगवान की जय। जय जय सीताराम। रामाय रामभद्राय रामचन्द्राय वेदसे, रघुनाथाय नाथाय सीताय पतये नमः। श्रीराम शरणं समस्त जगतां, रामं विना का गति, रामेण प्रतिहन्यते कलिमलं, रामाय कारयन् नमः। रामाद्रश्यति कालभीमभुजगो, रामस्य सर्वं वशे, रामे भक्तिरखण्डिता भवतु मे, राम त्वमेवाश्रयः। ध्यायेदाजानुबाहुं धृतशरधनुषं, बद्धपद्मासनस्थं, रामं रामानुजं सीतां, भरतं भरतानुजं, सुग्रीवं वायुसूनुं च प्रणमामि पुनः पुनः। यत्र यत्र रघुनाथकीर्तनं, तत्र तत्र कृतमस्तकाञ्जलिं, वास्तवानि परिपूर्णलोचनं, मारुतिं नमत राक्षसान्तकम्। रामो राजमणिः सदा विजयते, रामं रमेशं भजे, रामेण निहता निशाचरजनः, रामाय तस्मै नमः। रामान्नास्ति परायणं परतरं, रामस्य दासोऽस्म्यहम्, रामे चित्तलयः सदा भवतु मे, भो राम मामुद्धर। उल्लङ्घ्य सिन्धो सलीलं सलीलं, यशोकवह्निं जनकात्मजाय, आदाय तेनैव ददाह लङ्कां, नमामि तं प्राञ्जलिराञ्जनेयम्। राम रामेति रामेति, रमे रामे मनोरमे, सहस्रनाम तत्तुल्यं, राम नाम वरानने। बोलो श्री रामचंद्र भगवान की जय, वडवाड़ा भगवान की जय, षष्ठ प्रज्ञ स्वामी महाराज की जय, सद्गुरु भगवान की जय, हनुमान जी महाराज की जय। जय जय
સીતારામ. ભક્તવત્સલ શરણાગત વત્સલ દીનબંધુ કૃપા સિંધુ એવા ભગવાન રામના દિવ્ય ચરિત્રનું પાન કરતા પહેલા ભગવાનનું નામ જે કળિયુગમાં એકમાત્ર સમસ્ત મંગળનું મૂળ કલ્યાણની નિધિ છે એનો આશ્રય લઈ કીર્તન કરી પછી ભગવાનની કથા સુધાનું પાન કરીએ. શ્રી રામ